सुप्रभातम आजिर पंचांग ओ अमृत वचन। सुप्रभातम अद्य दिवसस्य पञ्चाङ्गम्। अद्य श्री श्वेतवराह कल्पस्य वैवस्वतमन्वन्तरः द्वितीयपरार्धः दक्षिणायनः हेमन्त ऋतुः मार्गशिरमासस्य कृष्णपक्षप्रतिपत्तिथिः सौरवासरश्च चुकाप्त षड्विंशत्यधिक एकपञ्चाशत्शतं विक्रमसंवत् 81-द्विसहस्रं नवेम्बर् मासस्य 16 तारिका। अद्य दिवसः सर्वेषां कृते मङ्गलमयं भवतु इति विभुपदारविन्दयोः विनम्रप्रार्थना। ସମୟକୁ ବୃଥା ନଷ୍ଟ କର ନାହିଁ, ତାହା ହିଁ ସମସ୍ତ ବିଭବର ଉତ୍ସ ବା ଜୀବନର ମାପକାଠି। ଅର୍ଥାତ୍ ପ୍ରତ୍ୟେକ ମୁହୂର୍ତ୍ତ ହିଁ ଅମୂଲ୍ୟ ଓ ଅମୃତ।